इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। केन्द्रीय मन्त्रिमण्डलेन 41,13,13 पञ्चपरियोजनाः अनुमोदिताः, यत्र 4 रेलपरियोजनाः एका राजमार्गपरियोजना वर्तते। केन्द्रीयमन्त्री अश्विनीवैष्णवः असूचयत् यत् सर्वकारेण प्रतिवर्षं प्रायः 30,100 अर्बुद अमेरिकी डॉलर मितं सार्वजनिकनिवेशः क्रियते, येन सततार्थिकविकासः संवृत्यते। सर्वोच्चन्यायालयः नीट यूजी प्रश्नपत्र गोप्यताभंग प्रकरणात् परं परीक्षा परिष्कारे राधाकृष्णन समित्याः संस्तुतीनां क्रियान्वयनाय केन्द्रसर्वकारस्य प्रतिवचनम् ऐच्छत्। कोलम्बियादेशे भीषणभूकम्पेन मृतानां संख्या 12,300 यावत् प्रवर्धिता। अपि च भारतेन प्रथमनिकषस्पर्धायां श्रीलङ्कादलं 65,100 धावनाङ्कैः पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां समुपविष्टेन केन्द्रीयमन्त्रिमण्डलेन अद्य 41,13,13 कोटिरूप्यकाणां पञ्चप्रमुखपरियोजनानाम् अनुमोदनं कृतम्। माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी की इस ऐतिहासिक थर्ड टर्म में इंफ्रास्ट्रक्चर के लिए जो बहुत महत्वपूर्ण फैसले लिए गए हैं, जो देश के लिए बुनियादी ढांचा है, देश के लिए एक फाउंडेशन है, वो प्रोजेक्ट्स 62 रेलवे प्रोजेक्ट्स हैं, 38 हाईवे प्रोजेक्ट्स हैं, 12 मेट्रो प्रोजेक्ट्स हैं। ये सारे के सारे स्ट्रेट अवे हमारे मिडिल क्लासेस और यूथ को बेनिफिट करने वाले प्रोजेक्ट्स हैं। इससे नई अपॉर्चुनिटीज बनेंगी। एतासु 4 रेलपरियोजनाः एका च राजमार्गपरियोजना समाविष्टा अस्ति। नवदिल्ल्यां मन्त्रिमण्डल उपवेशनानन्तरं प्रसारमाध्यमान् सम्बोधयन् केन्द्रीय सूचना प्रसारण मन्त्री अश्विनीवैष्णवः असूचयत् यत् रेल विभागस्य 4 बहुमार्ग परियोजनाः पश्चिमबंग, ओडिशा, तमिलनाडु, आन्ध्रप्रदेश राज्यानां 8 जनपदान् समावेक्ष्यन्ति। एतासु खड्गपुर भद्रक चतुर्थ रेलमार्गः, भद्रक हरिदासपुर चतुर्थ रेलमार्गः, गुम्मिडी पुंडी गुटूर तृतीय चतुर्थ रेलमार्गः सहैव कटक पारादीप तृतीय चतुर्थ रेलमार्ग परियोजनाः समाविष्टाः सन्ति। अनेन भारतीय रेलमार्ग सञ्जाले प्रायः 10,400 किलोमीटर परिमितस्य नूतनमार्गस्य योगः भविष्यति। 5 बहुत बड़े फैसले लिए हैं। पहले 4 प्रोजेक्ट्स हैं जो कि रेलवे के हैं और 5वां प्रोजेक्ट हाईवे का है। पहले 4 प्रोजेक्ट में जो हावड़ा से चेन्नई की रूट है, मेन लाइन है, इस मेन लाइन के क्वाड्रुपलिंग के डिसीजंस हैं और एक है कटक से पारादीप रेलवे लाइन का क्वाड्रुपलिंग का 3rd एंड 4th लाइन। और 5वां प्रोजेक्ट है मुजफ्फरपुर से सीतामढ़ी होते हुए सोनभद्र साइड तक ये 4 लेन हाईवे बनाने का। टोटल 13,041 करोड़ रुपीस के प्रोजेक्ट्स आज कैबिनेट ने अप्रूव किए। मन्त्रिणा स्पष्टीकृतं यत् 50,400 कोटिरूप्यकाणां व्ययेन युक्ताः एताः रेलपरियोजनाः 2030 वा वर्षपर्यन्तं सम्पूर्णाः भविष्यन्ति। श्रीवैष्णवः अवदत् यत् मार्गक्षमतायाः वृद्ध्या यातायात गतिशीलतायां महान् परिष्कारः भविष्यति, येन भारतीय रेलवे सञ्चालन दक्षता सहैव सेवा विश्वसनीयता सुदृढा संवर्तिष्यते। एताभिः परियोजनाभिः प्रायः 48,400 ग्रामाणां सम्पर्क व्यवस्था सुगमा भविष्यति। केन्द्रीय सूचना प्रसारण मन्त्री अश्विनी वैष्णवः प्रतिपादितवान् यत् भारतस्य आर्थिक विकासः सम्प्रति वैश्विक स्तरे मान्यतां प्राप्नोति। सहैव देशः 6% 8% यावत् तीव्रगत्या संवर्धते। सः अवदत् यत् विकासस्य अयम् उपक्रमः 4 प्रमुखस्तम्भेषु आधारितो वर्तते। अद्य नवदिल्ल्यां 26,200 तमवर्षस्य उत्तरप्रदेश जापान निवेश शिखर सम्मेलनं सम्बोधयन् श्रीवैष्णवः असूचयत् यत् निवेशः देशस्य विकास यात्रायाः महत्वपूर्णः भागः वर्तते, यत्र भारतं प्रतिवर्षं प्रायः 30,100 अर्बुद अमेरिकी डॉलर मितं यावत् धनं निवेशयति।
मन्त्रिणा स्पष्टीकृतं यत् वर्धित आर्थिक गतिविधिभिः देशः सततं विकासं रक्षितुं नूतन उद्योगावसरान् सृष्टुम् अथ च विकासस्य लाभान् समाजस्य प्रत्येकं वर्गं यावत् प्रापयितुं सफलो जातः। अत्रावसरे उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः प्रतिपादितवान् यत् भारत जापानयोः सहभागिता विकासे प्रौद्योगिक्यां समृद्धौ च आधारिता विद्यते। सः प्रोक्तवान् यत् उत्तरप्रदेशः सम्प्रति भारतस्य शीर्ष 3 अर्थव्यवस्थासु अन्यतमरूपेण उद्भूतः सहैव देशस्य समग्र विकासस्य चालकश्च संवृत्तः। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः प्रावोचत् यत् प्रौद्योगिक्याः प्रसारमाध्यमस्य अर्थनीतेः अथ च लोकनीतिक्षेत्राणां स्थितिः तीव्रगत्या परिवर्तते। सा एतत् तदा प्रतिपादितवती यदा भारतीय सूचना सेवायाः भारतीय सांख्यिकी सेवायाश्च प्रशिक्षु अधिकारिणः नवदिल्ल्यां राष्ट्रपतिभवने तया सह शिष्टाचारमेलनम् अकुर्वन्। अवसरेऽस्मिन् राष्ट्रपतिः अधिकारिभ्यः परामृष्टवती यत् ते स्वनिर्णयेषु विवेकशीलाः, व्यवहारे करुणापराः, सत्यनिष्ठाश्च भवेयुः। राष्ट्रपतिना एतदपि प्रतिपादितं यत् तेभ्यः प्रदत्तः अधिकारः निष्पक्षतया, विनयेन, समर्पणेन च जनतायाः सेवायै एकं महत्तरम् उत्तरदायित्वं धारयति। सर्वोच्चन्यायालयेन अद्य प्रतिपादितं यत् भविष्ये प्रश्नपत्र गोप्यताभंग निवारणाय राष्ट्रिय परीक्षा संस्थायाः संस्थागतकरणम् अतीव अनिवार्यं वर्तते। न्यायालयस्य अनुसारम् अस्याः कृते सुरक्षिता आधारभूत संरचना, समर्पितानि परीक्षा केन्द्राणि, सुदृढ़ा साइबर सुरक्षा प्रणाली, संस्थागत दक्षता अथ च परीक्षा संचालनाय एका स्थायी व्यवस्था आवश्यकी वर्तते। नीट यूजी 2026 प्रश्नपत्र प्रकटन प्रसंगे याचिकानां श्रवणं कुर्वन् उच्चन्यायालयेन केन्द्रीय शिक्षा मन्त्रालयस्य सचिवः आदिष्टः यत् सः राधाकृष्णन समित्याः संस्तुतीनां क्रियान्वयनाय स्वीक्रियमाणानां चरणानां विवरणसहितम् एकं शपथपत्रं न्यायालये प्रस्तुयादिति। प्रवर्तननिदेशालयेन 10 स्थानेषु अन्वेषणं कृतम्। मौलाना मोहम्मद अली जौहर परिसरेण रामपुरस्थेन मोहम्मद अली जौहर विश्वविद्यालयेन च सम्बद्धे धनशोधन प्रकरणे उत्तरप्रदेशे दिल्लीनगरे, रामपुरे, सहारनपुरे च विभिन्नेषु स्थानेषु प्रवर्तननिदेशालयेन सहसान्वेषणं प्रवर्तितम्। प्रवर्तननिदेशालयेन ज्ञापितं यत् धनशोधन निवारण अधिनियमस्य 2020 तमे वर्षे प्रवर्तितस्य अधिनियमस्यान्तर्गतम् अन्वेषणं कृतमिति। इदम् अन्वेषणं स्वायत्तकरदातृभिः माध्यमैः सर्वकारीय अनुबन्धनीतेः कथितविचलनस्य, ततः प्राप्तस्य धनस्य विश्वविद्यालयस्य अथवा परिसरस्य कृते सम्पत्तिनिर्माणे कथित उपयोगस्य च विषये वर्तते। लखनऊनगरे स्थितः मौलाना मोहम्मद अली जौहर परिसरः, यस्य मुख्य न्यासीरूपेण उत्तरप्रदेशस्य पूर्वमन्त्रिमण्डलीय मन्त्री आजम खान इत्येषः परिवारस्य सदस्यैः सह कार्यं निर्वहति। रामपुरमण्डले मोहम्मद अली जौहर विश्वविद्यालयं सार्वजनिकविश्वविद्यालयं च प्रचालयति। प्रवर्तननिदेशालयेन विज्ञापितं यत् अन्वेषणस्य प्रमुख उद्देश्यम् अपराधजनितधनस्य उद्घाटनं, वित्तीय अभिलेखानाम् अथ प्रलेखानां संग्रहणं, सर्वकारीयनिधेः उपयोगेन सम्बद्धानां डिजिटल साक्ष्याणां प्राप्तिश्च अस्ति। कोलम्बिया देशे 4.7 तीव्रतायां भूकम्पेन मृतकानां संख्या 12,300 यावत् वर्धिता। प्रायः 11,600 यावत् जनाः व्रणिताः, यस्मिन् 90,200 यावत् जनाः अद्यापि लुप्ताः सन्ति इति सूच्यते। भारतेन प्रथमनिकषस्पर्धायां श्रीलङ्कादलं 65,100 धावनाङ्कैः पराजितम् इति वार्ताः।